नमो नमः सर्वेषां कृते शुभनवरात्रिपर्व। अद्यतनदेव्याः अवतारः कात्यायनी देवी इति। कात्यायन ऋष्याश्रमे देव्याः अवतारः अभवत् इत्येव एतस्याः नाम कात्यायनी इति। माता कात्यायनी आनन्दस्वरूपिणी, स्वर्णकान्तिमयी, चतुर्भुजा, खड्गधारिणी, शक्तिस्वरूपिणी, रक्तवस्त्रधरा, सिंहवाहना च। देवी स्वललाटे चन्द्रं धरति। कात्यायनी देवी दुष्टशक्तिं निर्मूलनं कृत्वा धर्मं पालयति। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्यात् देवी दानवघातिनी। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।